नासदासीन्नो सदासीत्तदानीन्नासीद्रजो नो व्योमापरो यत् किमावरीवः कुहकस्य शर्मन्नम्भः किमासीद्गहनं गभीरम् न मृत्युरासीदमृतन्न तर्हि न रात्र्या अह्न आसीत् प्रकेतः आनीदवातं स्वधया तदेकं तस्माद्धान्यन्न परः किञ्चनास तम आसीत् तमसा गूढमग्रे प्रकेतं सलिलं सर्वमाहिदम् तुच्छेनाभ्वपिहितं यदासीत् तपसस्तन्महिना जायतैकम् कामस्तदग्रे समवर्तताधिमनसो रेतः प्रथमै यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतीक्ष्या कवयो मनीषा तिरश्चीनो विततो रश्मिरेषा मधस्विदासीदुपरि स्विदासीत् रेतोधा आसन् महिमान आसन् स्वधा अवस्थात् प्रयतिः परस्तात् को अद्धावेदक इह प्रवोचत् कुत आजाता कुत इयं विसृष्टिः अर्वाग्देवा अस्य विसर्जनेनाथा को वेदयत आबभूव इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमे व्योमंसो अंगवेद यदि वा न वेद ॐ शान्तिः शान्तिः शान्तिः।